ॐ श्रौत्रार्हन्ति च निर्गुणैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य आत्मनेपदप्रकरणं पठन्तः स्मः तिङन्ते। आत्मनेपदप्रकरणस्यास्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे तत्र सर्वादौ वयं समस्तृतीयायुक्तात् दानश्च साचेत् चतुर्थ्यर्थे इति सूत्रद्वये समः इति यत् पदं भवति तत् पदं तत्र षष्ठ्यन्तं भवति, पञ्चम्यन्तं न भवति। षष्ठ्यन्तं यदा स्वीक्रियते तदा प्रकृते नाम दानधातोः अपि च चरधातोः सम्बन्धी यः सम् इति भवति तस्मात् परतः तत्र व्यवहितो वा अव्यवहितो वा यदि चरधातुः दानधातुः वा भवति तदा अव्यवहिते सत्यपि अव्यवहिते तु भवत्येव, व्यवहिते सत्यपि आत्मनेपदत्वं भवति इति एवं तत्र उक्तम्। पूर्वसूत्रे समः इति षष्ठी, तेन सूत्रद्वयमिदं व्यवहितेऽपि प्रवर्तते, रथेन समुदाचरते, दास्या सम्प्रयच्छते इति तत्र एतदुदाहरणद्वयम् अस्माभिः दृष्टम्। ततः अग्रिमं सूत्रं पठितम् उपाद्यमस्वकरणे। नाम उप एतस्मात् परतः यम् इति धातोः आत्मनेपदप्रत्ययः भवति स्वकरणे अर्थे गम्यमाने इति। स्वकरणं स्वीकारः इति तत्रोक्तं, भार्याम् उपयच्छते इति उदाहरणं तत्र दृष्टं। ततः अनन्तरं विभाषोपयमने इति सूत्रं पठितम्। इदं तु द्वितीयपादस्थं भवति। तत्र यमः सिच् किद् वा स्यात् विवाहे इति। तत्र नाम कितः फलं, कित्करणस्य फलं तु विकल्पेन तत्र अनुनासिकलोपः। अतः रामः सीताम् उपायत, रामः सीताम् उपायांस्त इति उभयथापि उदाहरणं दृष्टम्। उदवोढ इति अर्थः इति तत्र उक्तम्। ततः गन्धनाङ्गे उपयमे तु पूर्वविप्रतिषेधात् नित्यं कित्वम्, अर्थात् यमो गन्धने इत्यनेन इत्युक्तम्। अतः तत्र तु उपायत इत्येव। ततः ज्ञाषु स्मृदृशां सनः इति सूत्रं पठितं। सन्नन्तानां ज्ञाषु स्मृदृशां प्राग्वत् अर्थात् आत्मनेपदविधानं भवति। तत्र क्रमशः धर्मं जिज्ञासते, शुश्रूषते, सुस्मूर्षते, दिदृक्षते इति इमानि रूपाणि दृष्टानि। सर्वासु च विभक्तिषु अत्र अस्माभिः क्षन्तव्यः। एवं विभक्तयोपि भवन्ति एव लकारेषु, सर्वेषु लकारेषु सर्वाणि रूपाणि अस्माभिः दृष्टानि। अस्तु, ततः ज्ञाषु संसृशां सनः इत्यत्र ज्ञाधातोः विषये कश्चन निषेधः पठितः, पठ्यमानश्च अस्ति। नानोर्ज्ञः इति, नाम अनु इति उपसर्गपूर्वकात् ज्ञाधातोः न किन्न, नाम सन्नन्तात् ज्ञाधातोः न किन्न, नाम आत्मनेपदप्रत्ययः न इति तत्र उच्यते। तर्हि तत्र उदाहरणम् अनुजिज्ञासति इति अस्माभिः दृष्टं।
अनुजिज्ञासति इत्यत्र परस्मैपदमेव भवति, अतः अनुपूर्वकत्वं ज्ञाधातोः वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। शुश्रूषते इति अध्यनगमां सनि इति दीर्घः, इको झल् इति सनि कित्वं, शुकः किति अण्निषेधः, सुस्मूर्षते इति स्मृधातोः सनि अध्यन इति दीर्घे उदोष्ठ्यपूर्वस्य इत्युत्वे रपरत्वे हलिच इति दीर्घः। नानोर्ज्ञः अनुपूर्वात् ज्ञाधातोः सन्नन्तात् नात्मनेपदमित्यर्थः। पुत्रम् अनुजिज्ञासति इति अनुज्ञातुम् इच्छति इति तत्र अर्थः दृष्टः इति एतावत् पर्यन्तः च व्याख्याभागः गते पाठे पठितोऽभूत्। अयम् अस्माकं क्रमे 15 पाठः आत्मनेपदप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे आत्मनेपदप्रकरणस्यास्य तत्र 16 पाठः आरब्धो भवति। 16 अस्मिन् पाठे तत्र अस्माभिः अनु उपसर्गपूर्वकज्ञाधातोः आशीर्लिङ्ग आरभ्यरूपाणि वक्तव्यानि सन्ति। गते पाठे लट आरभ्य विधिलिङ्गं यावत् अस्माभिः अत्र रूपाणि उक्तानि। तत्र आशीर्लिङ्गि अनुजिज्ञास्यात्, अनुजिज्ञास्यास्ताम्, अनुजिज्ञास्यासुः, अनुजिज्ञास्याः, अनुजिज्ञास्यास्तम्, अनुजिज्ञास्यास्त, अनुजिज्ञास्यासम्, अनुजिज्ञास्यास्व, अनुजिज्ञास्यास्म। ततः लुङि अनुजिज्ञासीत्, अनुजिज्ञासिष्टाम्, अनुजिज्ञासिषुः, अनुजिज्ञासीः, अनुजिज्ञासिष्टम्, अनुजिज्ञासिष्ट, अनुजिज्ञासिषम्, अनुजिज्ञासिष्व, अनुजिज्ञासिष्म। ततः लृङ्लकारे अनुजिज्ञासिष्यत्, अनुजिज्ञासिष्यताम्, अनुजिज्ञासिष्यन्, अनुजिज्ञासिष्यः, अनुजिज्ञासिष्यतम्, अनुजिज्ञासिष्यत, अनुजिज्ञासिष्यम्, अनुजिज्ञासिष्याव, अनुजिज्ञासिष्याम इति लृङि च रूपाणि भवन्ति। अधुना अग्रे कश्चन विचारः अत्र क्रियमाणः वर्तते। तं विचारं वयं पश्यामः। आदौ मूले कृतस्य विचारस्य अवगमनाय अथवा क्रियमाणे विचारे प्रवेशाय व्याख्याता याम् अवतरणिकां निबध्नन् वर्तते ताम् अवतरणिकां पश्यामः। कथयति, ननु सर्पिषा प्रवर्तितुमिच्छति इत्यर्थे सर्पिषः अनुजिज्ञासते इत्यत्रापि अपह्नवेज्ञः अकर्मकाच्च इत्यात्मनेपदस्यापि अनेन निषेधे सति सन्नन्तात् परस्मैपदमेव स्यात् इत्यत आह पूर्वसूत्रस्यैवेति। मूले पश्यन्तु, पूर्वसूत्रस्यैवायं निषेधः। पूर्वसूत्रं नाम ज्ञाशु सदृशान् सनः इत्यस्य एव अयं निषेधः भवति। एवञ्च सर्पिषः अनुजिज्ञासते इति अकर्मकाच्च इति आत्मनेपदं निर्बाधम् इति भावः। अतः आत्मनेपदम् अत्र निर्बाधमेव इत्युच्यते। तत्र कथयति, ननु अकर्मकाच्च इति ज्ञाधातोः आत्मनेपदे सन्नन्तात् कथम् आत्मनेपदलाभः इत्यत आह पूर्ववदिति। कोक्तं पूर्ववत् मूले पूर्ववत् तत्तु अग्रे आगमिष्यति। अस्तु अस्तु अस्तु। अतः व्याख्यायाः इतः या अवतरणिका अस्ति ननु इत्यतः आरभ्य तां पश्चात् पश्यामः। तत्र मूले यदुक्तं तत् पश्यामः।
किमुक्तं नाम पूर्वसूत्रस्य एव अयं निषेधः नाम ज्ञाशु स्मृतिर्षान्तनः इत्यस्य एव अयं निषेधः भवति अपहन्वेज्ञः अथवा तत् अकर्मकाच्च इत्यादिकस्य तु अयं निषेधः न भवति कुतो न भवति इति चेत् तत्र मूले कथयति अनन्तरस्य इति न्यायात् अयं न्यायः अस्माभिः असकृत्श्रुतः वर्तते अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति तत्र उक्तत्वात् समीचीनं तेनेह न सर्पिषः अनुजिज्ञासते अतः प्रकृते तदेव अकर्मकत्वम् अस्य भवति पुत्रम् अनुजिज्ञासति इति वत् सकर्मकत्वं नास्ति अकर्मकत्वम् अत्र वर्तते अतः अर्थः कः सर्पिषः प्रवर्तितुम् इच्छति इत्यर्थः अतः सर्पिषः अनुजिज्ञासते इत्यत्र आत्मनेपदं भवत्येव इति तत्र उच्यते समीचीनम् अतः अत्र आदौ अग्रिमविचारे प्रवेशनात् पूर्वम् अत्र वयं विचारं करिष्यामः तत्र कथयति किं मूले सर्पिषः प्रवर्तितुमिच्छति इत्यर्थः न सर्पिषः अनुजिज्ञासते इत्यस्य अर्थः उच्यमानः अस्ति अत्र तु अस्य अकर्मकत्वम् अस्ति एव समीचीनम् इदानीम् अग्रे पुनः उच्यमानमस्ति अस्तु अग्रिमं विचारं पठित्वा अत्र रूपाणि पश्यामः कथयति ननु अकर्मकाच्च इति ज्ञाधातोः आत्मनेपदे सन्नन्तात् कथम् आत्मनेपदलाभः इत्यत आह पूर्ववदिति मूले उक्तं खलु पूर्ववत्सनः इति तं अकर्मकाच्च इति केवलाद्विधानात् एवं खलु कथयति केवलात् सन् विहीनात् धातोः आत्मनेपदविधानात् सन्नन्तादपि तस्मात् पूर्ववत्सनः इति आत्मनेपदमित्यर्थः एवं खलु अकर्मकाच्च इत्यनेन आत्मनेपदत्वं न भवति अत्र क्व सर्पिषः अनुजिज्ञासते तर्हि केन भवति पूर्ववत्सनः इत्यनेन भवति अतः अकर्मकाच्च इत्यनेन तु केवलात् ज्ञाधातोः विहितः वर्तते अयं तु केवलः ज्ञाधातुः न अयं तु सन्नन्तः ज्ञाधातुः भवति इति भावः एवं खलु तथापि अनु उपसर्गपूर्वकतया आत्मनेपदरूपाणि अपि वयं वदामः अनुजिज्ञासते अनुजिज्ञासेते अनुजिज्ञासन्ते अनुजिज्ञाससे अनुजिज्ञासेथे अनुजिज्ञासध्वे अनुजिज्ञासे अनुजिज्ञासावहे अनुजिज्ञासामहे ततः लिटि क्रीलिटि अनुजिज्ञासाञ्चक्रे अनुजिज्ञासाञ्चक्राते अनुजिज्ञासाञ्चक्रिरे अनुजिज्ञासाञ्चकृषे अनुजिज्ञासाञ्चक्राथे अनुजिज्ञासाञ्चक्रिड्वे अनुजिज्ञासाञ्चक्रे अनुजिज्ञासाञ्चक्रिवहे अनुजिज्ञासाञ्चक्रिमहे भुविलिटि अनुजिज्ञासां बभूव अनुजिज्ञासां बभूवतुः अनुजिज्ञासां बभूवुः अनुजिज्ञासां बभूविध अनुजिज्ञासां बभूवथुः अनुजिज्ञासां बभूव अनुजिज्ञासां बभूव अनुजिज्ञासां बभूविव अनुजिज्ञासां बभूविम असिलिटि अनुजिज्ञासामास अनुजिज्ञासामासतुः अनुजिज्ञासामासुः अनुजिज्ञासामास्यथ अनुजिज्ञासामासथुः अनुजिज्ञासामास अनुजिज्ञासामास अनुजिज्ञासामासिव अनुजिज्ञासामासिम ततः लुटि अनुजिज्ञासिता अनुजिज्ञासितारौ अनुजिज्ञासितारः अनुजिज्ञासितासे अनुजिज्ञासितासाथे अनुजिज्ञासिताध्वे अनुजिज्ञासिताहे अनुजिज्ञासितास्वहे अनुजिज्ञासितास्महे लृटि अनुजिज्ञासिष्यते अनुजिज्ञासिष्येते अनुजिज्ञासिष्यन्ते अनुजिज्ञासिष्यसे अनुजिज्ञासिष्येथे अनुजिज्ञासिष्यध्वे अनुजिज्ञासिष्ये अनुजिज्ञासिष्यावहे वहि अनुजिज्ञासिष्यामहि लोटि अनुजिज्ञासताम् अनुजिज्ञासेताम् अनुजिज्ञासन्ताम् अनुजिज्ञासथाः अनुजिज्ञासेथाम् अनुजिज्ञासध्वम् अनुजिज्ञासै अनुजिज्ञासावहै अनुजिज्ञासामहै ततः लङि अजिज्ञासता अजिज्ञासेताम्
अजिज्ञासन्त अजिज्ञासथाः अजिज्ञासेथाम् अजिज्ञासध्वम् अजिज्ञासे अजिज्ञासावहि अजिज्ञासामहि विधिलिङि जिज्ञासेत क्षन्तव्यः लङि पुनः वदामि अन्वजिज्ञासत अन्वजिज्ञासेताम् अन्वजिज्ञासन्त अन्वजिज्ञासथाः अन्वजिज्ञासेथाम् अन्वजिज्ञासध्वम् अन्वजिज्ञासे अन्वजिज्ञासावहि अन्वजिज्ञासामहि विधिलिङि अनुजिज्ञासेत अनुजिज्ञासेयाताम् अनुजिज्ञासेरन् अनुजिज्ञासेः अनुजिज्ञासेयाथां क्षन्तव्यः पुनः वदामि अनुजिज्ञासेत अनुजिज्ञासेयाताम् अनुजिज्ञासेरन् अनुजिज्ञासेथाः अनुजिज्ञासेयाथाम् अनुजिज्ञासेध्वम् अनुजिज्ञासेय अनुजिज्ञासेवहि अनुजिज्ञासेमहि लुङि अनुजिज्ञासिषीष्ट अनुजिज्ञासिषीयास्ताम् अनुजिज्ञासिषीरन् अनुजिज्ञासिषीष्ठाः अनुजिज्ञासिषीयास्थाम् अनुजिज्ञासिषीढ्वम् अनुजिज्ञासिषीय अनुजिज्ञासिषीवहि अनुजिज्ञासिषीमहि इति आशीर्लिङ्गि उक्तानि। अधुना लुङि वदामः अन्वजिज्ञासिष्ट अन्वजिज्ञासिषाताम् अन्वजिज्ञासिषत अन्वजिज्ञासिष्ठाः अन्वजिज्ञासिषाथाम् अन्वजिज्ञासिढ्वम् अन्वजिज्ञासिषि अन्वजिज्ञासिष्वहि अन्वजिज्ञासिष्महि लृङि तत्र अन्वजिज्ञासिष्यत् नैव अन्वजिज्ञासिष्यत अन्वजिज्ञासिष्येताम् अन्वजिज्ञासिष्यन्त अन्वजिज्ञासिष्यथाः अन्वजिज्ञासिष्येथाम् अन्वजिज्ञासिष्यध्वम् अन्वजिज्ञासिष्ये अन्वजिज्ञासिष्यावहि अन्वजिज्ञासिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। सम्यक्। आम्, एतत् सूत्रगतः विशेषश्च अत्र सम्पन्नः भवति नानोर्ज्ञः इति। अधुना अग्रिमं सूत्रम् अस्माभिः द्रष्टव्यं वर्तते। ज्ञाधातोः पूर्वं निषेधः उक्तः खलु, इदानीं श्रुवः क्वचित् निषेधः उच्यमानः वर्तते। तत्र सूत्रं प्रत्याङ्भ्यां श्रुवः इति। तत्र प्रत्याङ्भ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। श्रुवः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र नानोर्ज्ञः इत्यतः न इत्यनुवर्तते, अपि च आत्मनेपदम् इत्येतस्यापि अनुवर्तनं भवति। व्याख्याता कथयति उक्तन्नेति, मूले उक्तं खलु किम् आभ्याम्, आभ्यां नाम काभ्यां प्रत्याङ्भ्यां सन्नन्तात् श्रुवः ज्ञाश्रुसुन्दरदृशान्तसनः इत्यतः सनः इत्यपि अनुवर्तते। तदन्तविधिना सन्नन्तात् इत्यर्थः लभ्यते। आभ्यां सन्नन्तात् ध्रुवः नाम आभ्याम् उपसर्गाभ्यां परतः श्रूधातुः यदि भवति स च सन्नन्तः यदि भवति तदा तस्मात् परतः आत्मनेपदविधानं न भवति इति सूत्रस्य अर्थः। तदेव व्याख्याता कथयति आत्मनेपदं नेत्यर्थः इति। आत्मनेपदं न भवति इति भावः। कथयति प्रत्याङौ इह उपसर्गौ एव गृह्येते व्याख्यानात् इति कथयति। नाम उपसर्गत्वम् अनयोः वर्तते वा कर्मप्रवचनीयत्वम् अनयोः वर्तते वा इति अग्रे विचारः करिष्यते। परन्तु वयं ततः पूर्वं प्रकृते श्रुधातोः प्रति अपि च आ इति उपसर्गद्वयपूर्वकस्य परस्मैपदरूपाणि कथयामः। आदौ तावत् प्रति
शुश्रूषति इत्यादीनि रूपाणि कथयामः। लटि प्रतिशुश्रूषति, प्रतिशुश्रूषतः, प्रतिशुश्रूषन्ति, प्रतिशुश्रूषसि, प्रतिशुश्रूषथः, प्रतिशुश्रूषथ, प्रतिशुश्रूषामि, प्रतिशुश्रूषावः, प्रतिशुश्रूषामः। ततः लिटि तत्रापि क्रीडिटि प्रतिशुश्रूषाञ्चकार, प्रतिशुश्रूषाञ्चक्रतुः, प्रतिशुश्रूषाञ्चक्रुः, प्रतिशुश्रूषाञ्चकर्थ, प्रतिशुश्रूषाञ्चक्रतुः, प्रतिशुश्रूषाञ्चक्र, प्रतिशुश्रूषाञ्चकार, प्रतिशुश्रूषाञ्चक्र, प्रतिशुश्रूषाञ्चक्रुव, प्रतिशुश्रूषाञ्चक्रुम। भूरिटि प्रतिशुश्रूषां बभूव, प्रतिशुश्रूषां बभूवतुः, प्रतिशुश्रूषां बभूवुः, प्रतिशुश्रूषां बभूविथ, प्रतिशुश्रूषां बभूवथुः, प्रतिशुश्रूषां बभूव, प्रतिशुश्रूषां बभूव, प्रतिशुश्रूषां बभूविव, प्रतिशुश्रूषां बभूविम। असिरिटि प्रतिशुश्रूषामास, प्रतिशुश्रूषामासतुः, प्रतिशुश्रूषामासुः, प्रतिशुश्रूषामासिथ, प्रतिशुश्रूषामासथुः, प्रतिशुश्रूषामास, प्रतिशुश्रूषामास, प्रतिशुश्रूषामासिव, प्रतिशुश्रूषामासिम। लुटि प्रतिशुश्रूषिता, प्रतिशुश्रूषितारु, प्रतिशुश्रूषितारः, प्रतिशुश्रूषितासि, प्रतिशुश्रूषितास्थः, प्रतिशुश्रूषितास्थ, प्रतिशुश्रूषितास्मि, प्रतिशुश्रूषितास्वः, प्रतिशुश्रूषितास्मः। लृटि प्रतिशुश्रूषिष्यति, प्रतिशुश्रूषिष्यतः, प्रतिशुश्रूषिष्यन्ति, प्रतिशुश्रूषिष्यसि, प्रतिशुश्रूषिष्यथः, प्रतिशुश्रूषिष्यथः, प्रतिशुश्रूषिष्यामि, प्रतिशुश्रूषिष्यावः, प्रतिशुश्रूषिष्यामः। लोटि प्रतिशुश्रूषतु, प्रतिशुश्रूषतात्, प्रतिशुश्रूषतां, प्रतिशुश्रूषन्तु, प्रतिशुश्रूषा, प्रतिशुश्रूषतं, प्रतिशुश्रूषतं, प्रतिशुश्रूता, प्रतिशुश्रूषाणि, प्रतिशुश्रूषाव, प्रतिशुश्रूषाम। ततः लङ्लकारः भवति। प्रत्यशुश्रूषत्, प्रत्यशुश्रूषतां, प्रत्यशुश्रूषन्, प्रत्यशुश्रूषः, प्रत्यशुश्रूषतं, प्रत्यशुश्रूषत, प्रत्यशुश्रूषं, प्रत्यशुश्रूषाव, प्रत्यशुश्रूषाम। सम्यक् विधिः प्रतिशुश्रूषेत्, प्रतिशुश्रूषेयात्, प्रतिशुश्रूषेत्, प्रतिशुश्रूषेतां, प्रतिशुश्रूषेयुः, प्रतिशुश्रूषेः, प्रतिशुश्रूषेतं, प्रतिशुश्रूषेत, प्रतिशुश्रूषेयं, प्रतिशुश्रूषेव, प्रतिशुश्रूषेम। आशीलिङ्गि प्रतिशुश्रूष्यात्, प्रतिशुश्रूष्यास्तां, प्रतिशुश्रूष्यासुः, प्रतिशुश्रूष्याः, प्रतिशुश्रूष्यास्तं, प्रतिशुश्रूष्यास्त, प्रतिशुश्रूष्यासं, प्रतिशुश्रूष्यास्व, प्रतिशुश्रूष्यास्म। ततः लुङि प्रत्यशुश्रूषीत्, प्रत्यशुश्रूषिष्टां, प्रत्यशुश्रूषिषुः, प्रत्यशुश्रूषीः, प्रत्यशुश्रूषिष्टं, प्रत्यशुश्रूषिष्टा, प्रत्यशुश्रूषिषं, प्रत्यशुश्रूषिष्व, प्रत्यशुश्रूषिष्म। लृङ्लकारे प्रत्यशुश्रूषिष्यत्, प्रत्यशुश्रूषिष्यतां, प्रत्यशुश्रूषिष्यन्, प्रत्यशुश्रूषिष्यः, प्रत्यशुश्रूषिष्यतं, प्रत्यशुश्रूषिष्यत, प्रत्यशुश्रूषिष्यः, प्रत्यशुश्रूषिष्य उत्तमपुरुष प्रत्यशुश्रूषिष्यं, प्रत्यशुश्रूषिष्याव, प्रत्यशुश्रूष्याम, प्रत्यशुश्रूषिष्याम। समीचीनम्। आङ् उपसर्गपूर्वकतयापि रूपाणि कथयामः। तत्र आशुश्रूषति, आशुश्रूषतः, आशुश्रूषन्ति, आशुश्रूषसि, आशुश्रूषथः, आशुश्रूषथ, आशुश्रूषामि, आशुश्रूषाव, आशुश्रूषाम। ततः लिटि तत्रापि क्रीलिटि आशुश्रूषाञ्चकार, आशुश्रूषाञ्चक्रतुः, आशुश्रूषाञ्चक्रुः, आशुश्रूषाञ्चकर्थ, आशुश्रूषाञ्चक्रतुः, आशुश्रूषाञ्चक्र,
आशुश्रूषाञ्चकार आशुश्रूषाञ्चक्र आशुश्रूषाञ्चकृव आशुश्रूषाञ्चकृम भूलिटि आशुश्रूषां बभूव आशुश्रूषां बभूवतुः आशुश्रूषां बभूवुः आशुश्रूषां बभूविध आशुश्रूषां बभूवथुः आशुश्रूषां बभूव आशुश्रूषां बभूव आशुश्रूषां बभूविव आशुश्रूषां बभूविम असिलिटि आशुश्रूषामास आशुश्रूषामासतुः आशुश्रूषामासुः आशुश्रूषामासिथ आशुश्रूषामासथुः आशुश्रूषामास आशुश्रूषामास आशुश्रूषामासिव आशुश्रूषामासिम ततः लुटि आशुश्रूषिता आशुश्रूषितारौ आशुश्रूषितारः आशुश्रूषितासि आशुश्रूषितास्थः आशुश्रूषितास्थ आशुश्रूषितास्मि आशुश्रूषितास्वः आशुश्रूषितास्मः ततः लृटि आशुश्रूषिष्यति आशुश्रूषिष्यतः आशुश्रूषिष्यन्ति आशुश्रूषिष्यसि आशुश्रूषिष्यथः आशुश्रूषिष्यथ आशुश्रूषिष्यामि आशुश्रूषिष्यावः आशुश्रूषिष्यामः ततः लोटि आशुश्रूषतु आशुश्रूषतु आशुश्रूषतात् आशुश्रूषताम् आशुश्रूषन्तु आशुश्रूषः आशुश्रूषतम् नैव आशुश्रूषतात् आशुश्रूषतम् आशुश्रूषत आशुश्रूषाणि आशुश्रूषाव आशुश्रूषाम लङि आशुश्रूषत् आशुश्रूषताम् आशुश्रूषन् आशुश्रूषः आशुश्रूषतम् आशुश्रूषत आशुश्रूषम् आशुश्रूषाव आशुश्रूषाम ततः विधिलिङि आशुश्रूषेत् आशुश्रूषेयाताम् आशुश्रूषेरन् आशुश्रूषेः आशुश्रूषेयाताम् आशुश्रूषेयुः आशुश्रूषेः आशुश्रूषेतम् आशुश्रूषेता आशुश्रूषेयम् आशुश्रूषेव आशुश्रूषेम आशिलिङि आशुश्रूष्यात् आशुश्रूष्यास्ताम् आशुश्रूष्यासुः आशुश्रूष्याः आशुश्रूष्यास्तम् आशुश्रूष्यास्त आशुश्रूष्यासम् आशुश्रूष्यास्व आशुश्रूष्यास्म लुङि आशुश्रूषीत् आशुश्रूषीत् आशुश्रूषिष्टाम् आशुश्रूषिषुः आशुश्रूषीः आशुश्रूषिष्टम् आशुश्रूषिष्ट आशुश्रूषिषम् आशुश्रूषिष्व आशुश्रूषिष्म लृङि आशुश्रूषिष्यत् आशुश्रूषिष्यताम् आशुश्रूषिष्यन् आशुश्रूषिष्यः आशुश्रूषिष्यतम् आशुश्रूषिष्यम् आशुश्रूषिष्यम् आशुश्रूषिष्याव आशुश्रूषिष्याम इमानि अत्र रूपाणि भवन्ति अधुना अग्रे विचारः क्रियते व्याख्यातः कथयति प्रत्याङ् इह उपसर्गौ एव गृह्यते व्याख्यानात् तदाह कर्मप्रवचनीयात् स्यादेवेति कर्मप्रवचनीयात् स्यादेवेति इति कथयति नाम आङ् वा प्रति वा इति कर्मप्रवचनीयत्वं यदि भजते तदा ततः परतः सन्नन्ताद्धातोः तु परस्मैपदत्वमेव भवति तत्र निषेधः न प्रवर्तते इति भावः यतः प्रकृतसूत्रे प्रति अपि च आङ् इत्यनयोः उपसर्गत्वमेव गृह्यते न तु कर्मप्रवचनीयत्वमपि इति भावः व्याख्यातः कथयति आत्मनेपदमिति शेषः देवदत्तं प्रति इति मूले उक्तं खलु देवदत्तं प्रति शुश्रूषते तत्र कथयति लक्षणेथम्भूत इति प्रतिः कर्मप्रवचनीयः लक्षणेथम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इत्यनेन इति भावः एवं खलु ततः अग्रे कथयति शदैश्चितः म्रियतेर्लुङ्लिङोश्च व्याख्यातं नाम पूर्वम् एतद् सूत्रद्वयमपि व्याख्यातं वर्तते इति भावः शदैश्चितः इति क्व व्याख्यातं भवन्तः स्मरन्ति किम् इति चेत् बुहादिप्रकरणे तत्र
शद्लुशातने इति धातोः पठनवेलायां शिदेश्चितः इति पठितं, तत्र पठितमासीत्। शिद्भाविनः अस्मात् आत्मनेपदं स्यात्, शीयते शशाद, एवं खलु। सिद्धभाविनः एव, एवं खलु। अतः तत्र शपः प्रसङ्गे एव तत्र आत्मनेपदत्वं पठितं। ततश्च अत्र क्रमे म्रियतेर्लुङ्निङोश्च इत्यपि पूर्वं व्याख्यातं। क्व व्याख्यातम् इति चेत् तुदादिगणे व्याख्यातं। मृङ् प्राणत्यागे इति धातोः पठनवेलायां तत्र कः अर्थः पठितः? लुङ्लिङोः शितश्च प्रकृतिभूतान् मृङस्तङ् स्यान्नान्यत्र, खलु। म्रियते, म्रियेते, म्रियन्ते इत्यादीनि रूपाणि तत्र पठितान्यासन् भवन्तः स्मरेयुः। नापि सद्यः स्मरणे न अस्ति तर्हि तत्र गत्वा पश्यन्ति पुनः यदि, तर्हि तत्र पठिताः विचाराः पुनः बुद्धौ नूतनाः जायेरन्, अथवा तेषाम् आवर्तनेन तत्र दार्ढ्यं गच्छेत्, एवं खलु। इति अत्र कश्चन विशेषः उक्तः। इदानीम् अग्रिमं सूत्रं पश्यामः। सूत्रम् असकृतपूर्वं यत् अस्माभिः श्रुतम्, अधुना तु पठनीयमस्ति अग्रे। सूत्रं भवति पूर्ववत्सनः इति। व्याख्यात्रापि पठ्यमानमस्ति, मूले अपि अस्ति। सूत्रे द्वे पदे भवतः। एकं तु पूर्ववत् इति, अस्य अव्ययत्वं भवति। अस्य पदमिदं वतिप्रत्ययान्तम् अव्ययं भवति। ततः सनः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति, एवं खलु। व्याख्याता कथयति पूर्वेण इव पूर्ववत्, पूर्वेणेव पूर्ववत्, तेन तुल्यम् इति तृतीयान्ताद्वतिः, तेन तुल्यं क्रिया चेद्वतिः इति पूर्वं पठितं खलु। अतः तेन अत्र वतिप्रत्ययो भवति, एवं खलु। अग्रे कथयति व्याख्याता पूर्वशब्देन सन् प्रकृतिर्विवक्षिता, एवं खलु। नाम सनः या प्रकृतिः, नाम सन् यस्मात् धातोः विहितः, सा प्रकृतिः अत्र पूर्वशब्देन विवक्षिता वर्तते। तदाह सनः पूर्व इत्यादि सूत्रार्थः द्रष्टव्यः। सनः पूर्वः यः धातुः तेन तुल्यं सन्नन्ताद् आत्मनेपदं स्यात्, एवं खलु। सनः पूर्वः यः धातुः अस्ति खलु, तेन तुल्यं सन्नन्ता, नाम तदात्मनेपदं चेत् तदेव सन्नन्तादपि भविष्यति। तस्य आत्मनेपदत्वं नास्ति चेत् आत्मनेपदत्वमपि न भविष्यति, सन्नन्तात् परस्मैपदत्वमेव भविष्यति। उभयपदित्वं चेत् सन्नन्तादपि उभयपदिनः उत्पत्तिः जायते इति भावः, एवं खलु। इति तु सूत्रार्थः। अधुना अत्र उदाहरणानि पश्यामः, अग्रे उदाह्रियते। तत्र अग्रे क्रियापदम् उदाहरणं दत्तमस्ति, एदिधिषते। व्याख्याता कथयति एदिधिषते इति। तत्र कथयति सन् प्रकृतेः एतद्धातोः आत्मनेपदित्वात् तत्प्रकृतिकसन्नन्तात् आत्मनेपदम् इति भावः। यतः एतद्धातोः आत्मनेपदप्रत्ययः विहितः, अतः सन् यस्मात् विहितः, एधितुम् इच्छति, अस्मिन् अर्थे खलु सन् विहितः। एतद्धातु आत्मनेपदी इति कृत्वा पूर्ववत्सनः। सन्नन्तादपि आत्मनेपदप्रत्ययविधानमेव भवति इति भावः, एवं खलु। रूपाणि वदामः। तत्र लटि
एदि धिषते इति खलु। तत् एधि सनः इडागमः भवति खलु। एध इस धी इति द्वित्वं भवति, एकाचो द्वे प्रथमस्य। अभ्यासकार्यं जष्ट्वादिकं कृत्वा एदि धिष इति सन्नन्तः धातुः भवति। अत्र लटि एदि धिषते, एदि धिषेते, एदि धिषन्ते, एदि धिषसे, एदि धिषेथे, एदि धिषध्वे, एदि धिषे, एदि धिषावहे, एदि धिषामहे। लिटि तत्रापि क्री लिटि। एदि दिशाञ्चक्रे, एदि दिशाञ्चक्राते, एदि दिशाञ्चक्रिरे, एदि दिशाञ्चक्रुषे, एदि दिशाञ्चक्राथे, एदि दिशाञ्चक्रिढ्वे, एदि दिशाञ्चक्रे, एदि दिशाञ्चक्रिवहे, एदि दिशाञ्चक्रिमहे। भुविलिटि एदि दिशां बभूव, एदि दिशां बभूवतुः, एदि दिशां बभूवुः, एदि दिशां बभूविथ, एदि दिशां बभूवथुः, एदि दिशां बभूव, एदि दिशां बभूव, एदि दिशां बभूविव, एदि दिशां बभूविम। असिलिटि एदि दिशामास, एदि दिशामासतुः, एदि दिशामासुः, एदि दिशामासिथ, एदि दिशामासथुः, एदि दिशामास, एदि दिशामास, एदि दिशामासिव, एदि दिशामासिम। लुटि एदि धिषिता, एदि धिषितारौ, एदि धिषितारः, एदि धिषितासे, एदि धिषितासाथे, एदि धिषिताद्वे, एदि धिषिताहे, एदि धिषितास्वहे, एदि धिषितास्महे। ततः लृटि एदि धिषिष्यते, एदि धिषिष्येते, एदि धिषिष्यन्ते, एदि धिषिष्यसे, एदि धिषिष्येथे, एदि धिषिष्यध्वे, एदि धिषिष्ये, एदि धिषिष्यावहे, एदि धिषिष्यामहे। लोटि एदि धिषताम्, एदि धिषयताम्, एदि धिषन्ताम्, एदि धिषत्थाम्, एदि धिषस्व, एदि धिषत्थाम्, एदि धिषयथाम्, एदि धिषध्वम् इति मध्यमः उत्तमे। एदि धिषै, एदि धिषावहै, एदि धिषामहै। लङि ऐदि धिषता, ऐदि धिषयताम्, ऐदि धिषन्त, ऐदि धिषथाः, ऐदि धिषयथाम्, ऐदि धिषध्वम्, ऐदि धिषे, ऐदि धिषावहि, ऐदि धिषामहि। ततः विधिनी एदि धिषयता, एदि धिषेयाताम्, एदि धिषेरन्, एदि धिषेथाः, एदि धिषेयाथाम्, एदि धिषेध्वम्, एदि धिषेय, एदि धिषेवहि, एदि धिषेमहि। ततः अग्रे लुङ्लकारः, क्षन्तव्यः, आशीलिङ्लकारः भवति। तत्र एदि धिषीष्ट, एदि धिषिषीयास्ताम्, एदि धिषिषीरन्, एदि धिषिषीष्ठाः, एदि धिषिषीयास्ताम्, एदि धिषिषीढ्वम्, एदि धिषिषीय, एदि धिषिषीवहि, एदि धिषिषीमहि। प्रथमपुरुषस्य एकवचने एदि धिषिषीय, एदि धिषिषीष्टा इति। अस्तु। लुङ्लकारे ऐदि धिषिष्ट, ऐदि धिषा, ऐदि धिषि, पुनः वदामि, ऐदि धिषिष्ट, ऐदि धिषिषाताम्, ऐदि धिषिषत, ऐदि धिषिष्ठाः, ऐदि धिषिषाथाम्, ऐदि धिषिध्वम्, ऐदि धिषिषि, ऐदि धिषिष्वहि, ऐदि धिषिष्महि। लृङि ऐदि धिषिष्यत, ऐदि धिषिष्येताम्, ऐदि धिषिष्यन्त, ऐदि धिषिषथाः, ऐदि धिषिष्येथाम्, ऐदि धिषिष्यध्वम्, ऐदि धिषिष्ये, ऐदि धिषिष्यावहि, ऐदि धिषिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे शीङ् धातोः सन्नन्तस्य उदाहरणं दीयते। शीशयिषते, एवं खलु। तत्र रूपाणि कथयामः। शीङ् शयन्, शीङ् स्वप्ने इति भवति खलु धातुः। शी स, शी इस शब्दं, शी इष द्वित्वादिकं कृत्वा शिशयिष, कः धातुः? शिशयिष इति धातुः सम्पद्यते। अत्र रूपाणि वदामः।
तत्र लटि शिशयिषते शिशयिषेते शिशयिषन्ते शिशयिषसे शिशयिषेथे शिशयिषध्वे शिशयिषे शिशयिषावहे शिशयिषामहे। ततः लिटि तत्र विक्रीलिटि शिशयिषाञ्चक्रे शिशयिषाञ्चक्राते शिशयिषाञ्चक्रिरे शिशयिषाञ्चक्रिषे शिशयिषाञ्चक्राथे शिशयिषाञ्चक्रिड्वे शिशयिषाञ्चक्रे शिशयिषाञ्चक्रिवहे शिशयिषाञ्चक्रिमहे। भुवि शिशयिषां बभूव शिशयिषां बभूवतुः शिशयिषां बभूवुः शिशयिषां बभूविथ शिशयिषां बभूवथुः शिशयिषां बभूव शिशयिषां बभूव शिशयिषां बभूविव शिशयिषां बभूविम। असिलिटि शिशयिषामास शिशयिषामासतुः शिशयिषामासुः शिशयिषामासिथ शिशयिषामासथुः शिशयिषामास शिशयिषामास शिशयिषामासिव शिशयिषामासिम। ततः लुटि शिशयिषिता शिशयिषितारौ शिशयिषितारः शिशयिषितासे शिशयिषितासाथे शिशयिषिताध्वे शिशयिषिताहे शिशयिषितास्वहे शिशयिषितास्महे। लृटि शिशयिषिष्यते शिशयिषिष्येते शिशयिषिष्यन्ते शिशयिषिष्यसे शिशयिषिष्येथे शिशयिषिष्यध्वे शिशयिषिष्ये शिशयिषिष्यावहे शिशयिषिष्यामहे। लोटि शिशयिषतां शिशयिषेतां शिशयिषन्तां शिशयिषस्व शिशयिषेथां शिशयिषध्वं शिशयिषै शिशयिषावहै शिशयिषामहै। लङि अशिशयिषत अशिशयिषेताम् अशिशयिषन्त अशिशयिषथाः अशिशयिषेथाम् अशिशयिषध्वं नैव अशिशयिषध्वम् उत्तमे। अशिशयिषे अशिशयिषेवहि अशिशयिषे अशिशयिषावहि अशिशयिषामहि। विधिलिङि शिशयिषेत् शिशयिषेयातां शिशयिषेरन् शिशयिषेः शिशयिषेयाथां शिशयिषेध्वं शिशयिषेय शिशयिषेवहि शिशयिषेमहि। ततः आशीर्लिङि शिशयिषिषीष्ट शिशयिषिषीयास्तां शिशयिषिषीरन् शिशयिषिषीष्ठाः शिशयिषिषीयास्थां शिशयिषिषीढ्वं शिशयिषिषीय शिशयिषिषीवहि शिशयिषिषीमहि। लुङि अशिशयिषिष्ट अशिशयिषिष्ट अशिशयिषिषीयास्ताम् अशिशयिषिषीरन् पुनः वदामि अशिशयिषिष्ट अशिशयिषिष्ट अशिशयिषिषाताम् अशिशयिषिषत अशिशयिषिष्ठाः अशिशयिषिषाथाम् अशिशयिषिड्वम् अशिशयिषिषि अशिशयिषिष्वहि अशिशयिषिष्महि। ततः लृङि अशिशयिषिष्यत अशिशयिषिष्येताम् अशिशयिषिष्यन्त अशिशयिषिष्यथाः अशिशयिषिष्येथाम् अशिशयिषिष्यध्वम् अशिशयिषिष्ये अशिशयिषिष्यावहि अशिशयिषिष्यामहि। एवं रूपाणि भवन्ति। अग्रे कथयति निविविक्षते व्याख्याता कथयति नेर्विषः इति आत्मनेपदविधानात् तत्प्रकृतिकसन्नन्तादपि आत्मनेपदम् इति भावः। एवं खलु। तत्र रूपाणि वदामः। आम् लटि नाम अत्र कः सन्नन्तः धातुः अत्र भवति निविविक्षा इति। लटि निविविक्षते निविविक्षाते निविविक्षन्ते
निविविक्षसे निविविक्षाथे निविविक्षध्वे निविविक्षे निविविक्षावहे निविविक्षामहे लिटि तत्रापि क्रीं लिटि निविविक्षाञ्चक्रे निविविक्षाञ्चक्राते निविविक्षाञ्चक्रिरे निविविक्षाञ्चकृषे निविविक्षाञ्चक्राथे निविविक्षाञ्चकृड्वे निविविक्षाञ्चक्रे निविविक्षाञ्चकृवहे निविविक्षाञ्चकृमहे भुवरिटि निविविक्षां बभूव निविविक्षां बभूवतुः निविविक्षां बभूवुः निविविक्षां बभूविथ निविविक्षां बभूवथुः निविविक्षां बभूव निविविक्षां बभूव निविविक्षां बभूविव निविविक्षां बभूविम असिरिटि निविविक्षामासा निविविक्षामासतुः निविविक्षामासुः निविविक्षामासिथ निविविक्षामासथुः निविविक्षामास निविविक्षामासा निविविक्षामासिव निविविक्षामासिम ततः लुटि निविविक्षिता निविविक्षितारौ निविविक्षितारः निविविक्षितासे निविविक्षितासाथे निविविक्षिताध्वे निविविक्षिताहे निविविक्षितास्वहे निविविक्षितास्महे लृटि निविविक्षिष्यते निविविक्षिष्येते निविविक्षिष्यन्ते निविविक्षिष्यसे निविविक्षिष्येथे निविविक्षिष्यध्वे निविविक्षिष्ये निविविक्षिष्यावहे निविविक्षिष्यामहे लोटि निविविक्षतां निविविक्षयतां निविविक्षन्तां निविविक्षस्व निविविक्षेथां निविविक्षध्वं निविविक्षै निविविक्षावहै निविविक्षामहै लङि न्यविविक्षता न्यविविक्षेतां न्यविविक्षन्ता न्यविविक्षथाः न्यविविक्षेथां न्यविविक्षध्वं न्यविविक्षेय निविविक्षेवहि निविविक्षेमहि लङि लङि खलु इमानि रूपाणि लोटः अनन्तरं लङि खलु वक्तव्यानि वदामि पुनः न्यविविक्षता न्यविविक्षेतां न्यविविक्षन्त न्यविविक्षथाः न्यविविक्षेथां न्यविविक्षध्वं न्यविविक्षे न्यविविक्षावहि न्यविविक्षामहि अधुना विधिलिङ्गि वदामि निविविक्षयता निविविक्षेयातां निविविक्षेरन् निविविक्षथाः निविविक्षेयाथां निविविक्षेध्वं निविविक्षेया निविविक्षेवहि निविविक्षेमहि आशीर्लिङ्गि निविविक्षिषीष्ट निविविक्षिषीयास्तां निविविक्षिषीरन् निविविक्षिषीष्ठाः निविविक्षिषीयास्थां निविविक्षिषीढ्वं निविविक्षिषीय निविविक्षिषीवहि निविविक्षिषीमहि ततः लुङि न्यविविक्षिष्ट न्यविविक्षिषातां न्यविविक्षिषत न्यविविक्षिष्ठाः न्यविविक्षिषाथां न्यविविक्षिढ्वं न्यविविक्षिषि न्यविविक्षिष्वहि न्यविविक्षिष्महि ततः लृङि न्यविविक्षिष्यता न्यविविक्षिष्येतां न्यविविक्षिष्यन्त न्यविविक्षिष्यथाः न्यविविक्षिष्येथां न्यविविक्षिष्यध्वं न्यविविक्षिष्ये न्यविविक्षिष्यावहि न्यविविक्षिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः अग्रे कः विचारः अस्ति इति पश्यामः मूले तावत् प्रत्युदाहरणं वर्तते पूर्ववत् किं बुभूषति एवं खलु नाम अत्र सन्धातुः सन्प्रत्ययः यस्मात् धातोः विहितः सः तु परस्मैपदी धातुः वर्तते भूधातोः परस्मैपदप्रत्ययः भवति भवति भवतः भवन्ति इत्यादीनि रूपाणि भवन्ति अतः सन्नन्तादपि आत्मनेपदं न भवति परन्तु परस्मैपदमेव भवति अतः बुभूषति बुभूषतः बुभूषन्ति इत्यादीनि रूपाणि अस्माभिः पूर्वं सूक्तान्येव सन्नन्तप्रकरणे अधुना अत्र अग्रे कः विचारः अस्ति इति पश्यामः कथयति ननु शदेश्चितः मृदेर्लुङ्लियोश्च सूत्रद्वयं पूर्वं पठितमित्युक्तं खलु द्वयोः सूत्रार्थोऽपि स्मृतः अस्माभिः कथयति लिङ्नोश्च इति आत्मनेपदविधानात् शिशत्सति मुमूर्षति इत्यत्रापि
सन्नन्तात् आत्मनेपदं स्यादित्यतः एवं खलु। शदेरित्यादि इति मूले पश्यन्तु। शदेः इत्यादिसूत्रद्वये नाम शदेश्चितः अपि च म्रियतेर्लुङ्लिङोश्च कथयति व्याख्याता आदिना म्रियतेर्लुङ्लिङोश्च इत्यस्य ग्रहणम् एवं खलु। कथयति मूले इति सूत्रद्वये सनो न इत्यनुवर्त्य वाक्यभेदेन व्याख्येयं। वाक्यभेदेन इति कथयिष्यति अग्रे व्याख्यातारं पश्यामः। कथयति शदेः इत्यादिसूत्रद्वये पूर्ववत्सनः इति नानोर्ज्ञः इत्यतः न इति चानुवर्त्य शदेर्म्रियतेश्च सन्नन्तात् आत्मनेपदं सन्नन्तात् न आत्मनेपदमिति व्याख्येयमित्यर्थः। शदेश्चितः म्रियतेर्लुङ्लिङोश्च इति तु सन्रहितात् असन्नन्तात् सन्नन्तात् तु न इति व्याख्येयमिति भावः एवं खलु। अतः सन्नन्ताभ्याम् आभ्यां मृ अपि च षित् एतद् किं षद् इति आभ्यां तु परस्मैपदमेव आत्मनेपदं न इति व्याख्याता अग्रे कथयति नन्वेवं सति शीयते म्रियते इत्यादौ आत्मनेपदं न नाम तर्हि तथा चेत् तर्हि तत्र आत्मनेपदं न लभ्येत इत्यतः वाक्यभेदेन इति मूले उक्तं खलु। वाक्यभेदेन व्याख्येयं कथयति कथं वाक्यभेदः भवति कथयति शदेश्चितः म्रियतेर्लुङ्लिङोश्च इति एकं वाक्यं सम्यक्। षिद्भाविनः शदेः आत्मनेपदं स्यात् मृङः लुङ्लिङ् प्रकृतिभूतात् षित् प्रकृतिभूतात् च आत्मनेपदं स्यात् न अन्यत्र इति अर्थः। तेन शीयते म्रियते ममार इत्यासिद्ध्यति पूर्वं साधितमस्माभिः। सनो नेत्यपरं वाक्यं शदेः म्रियतेश्च सन्नन्तात् आत्मनेपदमित्यपरं तेन शिषत्सति मुमूर्षति इत्यादौ नात्मनेपदमित्यर्थः एवं खलु इति भावः। अतः तत्र आम् सन्नन्तात् षद्धातोः शिषत्सति इत्यादीन्येव रूपाणि मृङ् धातोः च मुमूर्षति इत्यादीन्येव रूपाणि भवन्ति इति भावः। रूपाणि वदामः एकवारं। शिषत्स इति सन्नन्तस्य लटि शिषत्सति शिषत्सतः शिषत्सन्ति शिषत्ससि शिषत्सथः शिषत्सथः शिषत्सामि शिषत्सावः शिषत्सामः लिटि शिषत्साञ्चकार शिषत्साञ्चक्रतुः शिषत्साञ्चक्रुः शिषत्साञ्चकर्थ शिषत्साञ्चक्रतुः शिषत्साञ्चक्र शिषत्साञ्चकार शिषत्साञ्चकर शिषत्साञ्चकृव शिषत्साञ्चकृम भुविलिटि शिषत्सां बभूव शिषत्सां बभूवतुः शिषत्सां बभूवुः शिषत्सां बभूविध शिषत्सां बभूवथुः शिषत्सां बभूव शिषत्सां बभूव शिषत्सां बभूविव शिषत्सां बभूविम असिलिटि शिषत्सामास शिषत्सामासतुः शिषत्सामासुः शिषत्सामासिथ शिषत्सामासतुः शिषत्सामास शिषत्सामास शिषत्सामासिव शिषत्सामासिम लुटि शिषत्सिता शिषत्सितारौ शिषत्सितारः शिषत्सितासि शिषत्सितास्थः शिषत्सितास्थ शिषत्सितास्मि शिषत्सितास्वः शिषत्सितास्मः लृटि शिषत्सिष्यति शिषत्सिष्यतः शिषत्सिष्यन्ति शिषत्सिष्यत्सि शिषत्सिष्यथः शिषत्सिष्यथ शिषत्सिष्यामि शिषत्सिष्यावः शिषत्सिष्यामः लोटि शिषत्सतु शिषत्सतात् शिषत्सतां शिषत्सन्तु शिषत्स शिषत्सतात् शिषत्सतं शिषत्सता शिषत्सानि शिषत्साव शिषत्साम लङि अशिषत्सत् अशिषत्सताम् अशिषत्सन् अशिषत्सः अशिषत्सतम् अशिषत्सत अशिषत्सम् अशिषत्साव अशिषत्साम सम्यक्। ततः विधिः
शिषत्सेत् शिषत्सेतां शिषत्सेयुः शिषत्सेः शिषत्सेतं शिषत्सेत शिषत्सेयं शिषत्सेव शिषत्सेम एवं खलु। ततः आशीलिङ्गे शिषत्स्यात् शिषत्स्यास्तां शिषत्स्यासुः शिषत्स्याः शिषत्स्यास्तं शिषत्स्यास्त शिषत्स्यासं शिषत्स्यास्व शिषत्स्यास्म लुङि अशिषत्सीत् अशिषत्सिष्टाम् अशिषत्सिषुः अशिषत्सीः अशिषत्सिष्टम् अशिषत्सिष्ट अशिषत्सिषम् अशिषत्सिष्व अशिषत्सिष्म ततः लृङि अशिषत्सिष्यत् अशिषत्सिष्यताम् अशिषत्सिष्यन् अशिषत्सिष्यः अशिषत्सिष्यतम् अशिषत्सिष्यत अशिषत्सिष्यम् अशिषत्सिष्याव अशिषत्सिष्याम एवं खलु। इदानीमग्रे मृङ् प्राणदयागे इत्यस्मादपि सन्नन्तस्य इत्यस्मात् सन्नन्तस्य अपि रूपं दत्तमस्ति मुमूर्षति इति। अत्रापि परस्मैपदत्वमेव लटि मुमूर्षति मुमूर्षतः मुमूर्षन्ति मुमूर्षसि मुमूर्षत्थः मुमूर्षथ मुमूर्षामि मुमूर्षावः मुमूर्षाम ततः लिटि तत्रापि क्रीं लिटि मुमूर्षाञ्चकार मुमूर्षाञ्चकृतुः मुमूर्षाञ्चक्रुः मुमूर्षाञ्चकर्थ मुमूर्षाञ्चकृतुः मुमूर्षाञ्चक्र मुमूर्षाञ्चकार मुमूर्षाञ्चकर मुमूर्षाञ्चकृव मुमूर्षाञ्चकृम ततः भुविलिटि मुमूर्षां बभूव मुमूर्षां बभूवतुः मुमूर्षां बभूवुः मुमूर्षां बभूविथ मुमूर्षां बभूवथुः मुमूर्षां बभूव मुमूर्षां बभूव मुमूर्षां बभूविव मुमूर्षां बभूविम असिलिटि मुमूर्षामास मुमूर्षामासतुः मुमूर्षामासुः मुमूर्षामासिथ मुमूर्षामासथुः मुमूर्षामास मुमूर्षामास मुमूर्षामासिव मुमूर्षामासिम लुटि मुमूर्षिता मुमूर्षितारौ मुमूर्षितारः मुमूर्षितासि मुमूर्षितास्थः मुमूर्षितास्थ मुमूर्षितास्मि मुमूर्षितास्वः मुमूर्षितास्मः लृटि मुमूर्षिष्यति मुमूर्षिष्यतः मुमूर्षिष्यन्ति मुमूर्षिष्यसि मुमूर्षिष्यथः मुमूर्षिष्यथ मुमूर्षिष्यामि मुमूर्षिष्यावः मुमूर्षिष्यामः लोटि मुमूर्षतु मुमूर्षतात् मुमूर्षतां मुमूर्षन्तु मुमूर्ष मुमूर्षतात् मुमूर्षतं मुमूर्षत मुमूर्षाणि मुमूर्षाव मुमूर्षाम लङि अमुमूर्षत् अमुमूर्षताम् अमुमूर्षन् अमुमूर्षः अमुमूर्षतम् अमुमूर्षत अमुमूर्षम् अमुमूर्षाव अमुमूर्षाम विधिलिङि मुमूर्षेत् मुमूर्षेतां मुमूर्षेयुः मुमूर्षेः मुमूर्षेतं मुमूर्षेत मुमूर्षेयं मुमूर्षेव मुमूर्षेम आशीर्लिङि मुमूर्ष्यात् मुमूर्ष्यास्तां मुमूर्ष्यासुः मुमूर्ष्याः मुमूर्ष्यास्तं मुमूर्ष्यास्त मुमूर्ष्यासं मुमूर्ष्यास्व मुमूर्ष्यास्म लुङि अमुमूर्षीत् अमुमूर्षिष्टाम् अमुमूर्षिषुः अमुमूर्षीः अमुमूर्षिष्टम् अमुमूर्षिष्ट अमुमूर्षिषम् अमुमूर्षिष्व अमुमूर्षिष्म लृङि अमुमूर्षिष्यत् अमुमूर्षिष्यताम् अमुमूर्षिष्यन् अमुमूर्षिष्यः अमुमूर्षिष्यतम् अमुमूर्षिष्यत अमुमूर्षिष्यम् अमुमूर्षिष्याव अमुमूर्षिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति मूले आम् प्रत्ययवत् क्रियोनुप्रयोगस्य एधाञ्चक्रे नाम इदं सूत्रं पूर्वं पठितमस्ति भवन्तः स्मरेयुः भुवादिप्रकरणे। अत्र प्रकरणानुरोधेन तस्य स्मरणं क्रियमाणं वर्तते। आम् प्रत्ययवत् क्रियोनुप्रयोगस्य एवं खलु नाम अनुप्रयुक्तस्य क्रियधातुः अनुप्रयुक्तः यः भवति सः उभयपदी भवति खलु। तर्हि तस्मात् परस्मैपदत्वमपि आत्मनेपदत्वमपि इति वा इति चेत् न। आम् प्रत्ययः यस्मात् विहितः सः यत्पदं भजते तदेव पदं प्रकृते आम् प्रत्ययान्तादपि प्रयुक्तात् क्रियधातोः भवति। एदहाञ्चक्रे एदधातुः आत्मनेपदी इति कृत्वा अनुप्रयुक्तात्
आमन्तात् अनुप्रयुक्तात् क्रियधातोः अपि आत्मनेपदमेव भवति इति सुष्ठु अस्माभिः पूर्वं पठितं सम्यक्। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते आत्मनेपदप्रकरणस्यास्य 16 एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।